Hari Om, Shri Gurubhyo Namaha. Let's start today's session. नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। प्रतिभा जी, are you ready? जय श्री कृष्ण। यस वीणा जी। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। ज्ञानदीपेन भास्वता तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आदिदेवम् अजं विभुम्। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम्। आहुस्त्वां ऋषयः सर्वे आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा देवर्षिर्नारदस्तथा असितो देवलो व्यासः असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। स्वयं चैव ब्रवीषि मे। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा
असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्यतं मन्ये सर्वमेतद्यतं मन्ये सर्वमेतद्रुतं मन्ये सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव। यन्मां वदसि केशव। न हि ते भगवन् त्वक्तिम् न हि ते भगवन् व्यक्तिम् विदुर्देवान दानवाः। विदुर्देवानदानवाः सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः। सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। वेत्तत्त्वं पुरुषोत्तम भूतभावन भूतेश भूतभावन भूतेश देवदेव जगत्पते। देवदेव जगत्पते स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमम् भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् याभिर्विभूतिभिर्लोकान् इमांस्त्वं व्याप्य तिष्ठसि। इमां इमां त्वां व्याप्य तिष्ठसि वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। याभिर्विभूतिभिर्लोकान् इमांस्त्वं व्याप्य तिष्ठसि। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिम् कथं विद्यामहं योगिन् त्वं सदा परिचिन्तयन्।
त्वं सदा परिचिन्तयन् केषु केषु च भावेषु केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया चिन्त्योऽसि भगवन्मया कथं विद्यामहं योगिन् त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया कथं विद्यामहं योगिन् त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् शृण्वतो नास्ति मे मृतम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे नास्त्यन्तो विस्तरस्य मे श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश अहमात्मा गुडाकेश सर्वभूताशयस्थितः सर्वभूताशयस्थितः अहमादिश्च मध्यं च अहमादिश्च मध्यं च भूतानामन्त एव च भूतानामन्त एव च अहमात्मा गुडाकेश सर्वभूताशयस्थितः
अहमादिश्च मध्यं च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। Thank you, Pratibhaji. So any doubts in this? One, the small mistake is there in yogin, in 17. Katham vidyamaham yogin. It has to be yogin, not yogim. Okay. Any other doubts apart from this? In the book it is written as Twam. It is Tvam, no? It is not Twam. Twam Sada. Yeah. Tvam sada. Yeah. It's Tvam. Katham vidyamaham yogin tvam sada parichintayan. So any other doubts? Okay, now let's go to practice last week's shlokas. Pannagaji. नमस्ते। श्रीपरमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। श्रीकृष्ण। Thank you, Pannagaji. Yeah, let's go to today's shlokas. Yeah. Anybody to start with? Shloka 11. Let's start, Yes. Junaji. Yes, please. Tesham evanukam partham ahamajnanajam tamaha
नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। Yeah. बहुस्त्वां ऋषयः सर्वे देवर्षिनारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः। स्वयमेवात्मनात्मानं वेत्य त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। Shloka 16. I'll do that. Yeah. वक्तुमर्हस्य शेषेण दिव्यह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं व्याप्य तिष्ठसि। कथं विद्धामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यत्य कुरु श्रेष्ठ नास्त्यन्तो विस्तरास्य मे। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। Okay. Any doubts or anything? Anyone wants to repeat any of the shlokas? Okay. Then let's close this session and join for Gita Chintana. Next week, we are celebrating Gita Jayanti next Sunday on 15th. So, and let's resume our practice session from next year. So next week, it is Gita Jayanti celebration. So, How long it may take when you verse all the 18? 3 hours. Okay. Generally, What time does it start? UK time 2 p.m. Okay. So anybody interested, like you can chant, you can lead a chapter. Yeah. I heard from Neetaji. I'm not sure whether I'll be there in a place where, where I can get Oh. access to, my Wi-Fi and all. Okay. Thank you. Okay. Sri Krishna Arpanamastu. Thank you. Thank you. Thank you. Arpanamastu. Jai Shri Krishna.